नमस्कार मित्राणि शुभसन्ध्या। समाजे वयं पश्यामः प्रत्येक महापुरुषस्य केचन सिद्धान्ताः भवन्ति एव। तथैव प्रत्येक सङ्घटनस्य प्रत्येक समाजस्य सर्वेषां केचन सिद्धान्ताः भवन्ति। तेषां सिद्धान्तानां सम्यक् रूपेण परिपालनेन ताः संस्थाः सम्यक् रूपेण आजीवनं चलति एव। तथैव भाषाशिक्षणक्षेत्रे अपि केचन सिद्धान्ताः सन्ति। तेषां सिद्धान्तानां परिपालनेन संस्कृतशिक्षकः सर्वदा अग्रे सरति। अद्य वयं चर्चां कुर्मः संस्कृतभाषाशिक्षणसिद्धान्तानां विषये एव। यदि भवन्तः शिक्षाशास्त्री प्रवेशपरीक्षार्थं यदि सिद्धतां कुर्वन्ति तत्र तृतीयभागे शिक्षण अभिरुचि इति सन्दर्भे प्रथमभागः भवति संस्कृतभाषाशिक्षणस्य सिद्धान्तः। अद्य वयम् आलोचनां कुर्मः संस्कृतभाषाशिक्षणस्य सिद्धान्तानां विषये। प्रत्यहं रात्रौ 9 वयं शिक्षण अभिरुचीनां सम्पर्के चर्चां कुर्मः, पुनश्च केचन परीक्षोपयोगी प्रश्नानां सम्पर्के अपि आलोचनं कुर्मः एव। सामान्यरूपेण एकवारं पश्यन्तु एव शिक्षण अभिरुचि सम्पर्के के विषयाः सन्ति। प्रारम्भिकसमये शिक्षा सिद्धान्ताः, तदनु शिक्षकगुणाः, शिक्षायाः उद्देश्यम्, अनुशासनं, शिक्षणवृत्ति, कक्षा प्रबन्धनं, शिक्षकभूमिका, शिक्षणस्य उद्देश्य, प्राचीनशिक्षा, गृहकार्यं, शिक्षा प्रति चेतना, शिक्षा आयोगः, शिक्षा समस्याः, पुनश्च जीवनमूल्यशिक्षा, शिक्षा मनोविज्ञानं, शिक्षायाः इतिहासः। एतेषां सम्पर्के प्रत्यहं मुख्यतः पश्यामः चेत् 16 बिन्दवः सन्ति। एतेषां विषये प्रत्यहं रात्रौ 9 चर्चां कुर्मः। सम्प्रति अद्य केवलं चर्चयामः एव शिक्षणः सिद्धान्तानां सम्पर्के। शिक्षणार्थं के सिद्धान्ताः सन्ति, यथा प्रत्येकसंस्थायाः केचन सिद्धान्ताः भवन्ति, प्रत्येकमहापुरुषस्य यथा सिद्धान्ताः सन्ति, तथैव शिक्षायाः के सिद्धान्ताः सन्ति तेषां विषये चर्चां कुर्मः एव। भाषाशिक्षणस्य सिद्धान्तः पश्यन्तु। शिक्षणे सिद्धान्तस्य आवश्यकता किमर्थमस्ति? शिक्षणे बालानां रुचीनां प्रवृत्तीनां व्यक्तिगतविभिन्नतानां विषये विशेषं ध्यानं दातव्यं। यदा वयं छात्रान् पाठयामः, बालान् इत्युक्ते छात्रान् पाठयामः, तस्मिन् समये अस्माकं ध्यानं भवेत्। छात्राणां रुचयः कस्मिन् क्षेत्रेषु सन्ति, छात्राणां रुचिः कस्मिन् क्षेत्रेषु सन्ति, केषु क्षेत्रेषु सन्ति, छात्राः केषु कार्यं कर्तुम् इच्छन्ति, केषु तेषां प्रवृत्तिः अस्ति, तत्रापि ध्यानं भवेत् एव। पुनश्च अस्माकं कक्षायां सर्वे छात्रापि समानाः न भवन्ति। कश्चन महाज्ञानी भवति, कश्चन सामान्यबुद्धिवान् भवति, कश्चन मन्दबुद्धिः भवति। अस्मासु अपि केचन तथैव सन्ति, केचन अनुक्षणमेव मम नाम वाणीम् अवगन्तुं शक्नुवन्ति, केचन सामान्यरूपेण अनुवादमपि इच्छन्ति। भिन्नभिन्नविषयः अस्ति एव। अतः शिक्षणे बालानां रुचीनां प्रवृत्तीनां पुनश्च व्यक्तिगतविभिन्नताविषये सर्वदा ध्यानं दातव्यमेव। शिक्षादानप्रणाली सुसम्यक् कर्तुं केचन सिद्धान्ताः सन्ति। अस्माकं शिक्षादानप्रणाली किं भवतु? सम्यक् भवतु। इत्युक्ते यथा सम्यक् रूपेण वयं पाठयिष्यामः छात्रान्, सम्यक् रूपेण छात्रान् बोधयिष्यामः, छात्राः अपि अस्माकं वाणीम् अपि सम्यक्तया अवगच्छन्तु। एतदर्थम् अस्माकं किम् अस्ति? मुख्यमेव केचन शिक्षणसिद्धान्ताः सन्ति, केचन सिद्धान्ताः सन्ति। अग्रे तेषां विषये केचन सिद्धान्ताः, तेषां विषये चर्चां कुर्मः एव। एतानि सूत्राणि छात्राणां शिक्षणस्तरं वर्धयति। इति वदामः चेत् एते खलु ये सूत्राणि सन्ति एव, ये सिद्धान्ताः सन्ति, ते किं कुर्वन्ति? छात्राणां शिक्षणस्तरं वर्धयति एव। एते सिद्धान्ताः सर्वदा किं कुर्वन्ति? छात्राणां शिक्षणस्तरम् एव वर्धयन्ति। अतः एतेषां सिद्धान्तानां विषये सर्वदा ध्यानं दातव्यं। पश्यामः केचन ते सिद्धान्ताः। मुख्यतः पश्यामः चेत् बहवः सिद्धान्ताः सन्ति, किन्तु मूलरूपेण पश्यामः चेत् 7-8 सिद्धान्ताः एव सर्वदा स्वीकरणीयः भवति एव। यथा प्रारम्भिकसमये नियोजनस्य सिद्धान्तः, कार्यशीलतायाः सिद्धान्तः, रुचेः सिद्धान्तः, तथैव अभिप्रेरणा अथवा पुनर्वलनस्य सिद्धान्तः, व्यक्तिगतपरिवर्तनस्य सिद्धान्तः, जीवन योजनस्य सिद्धान्तः, आवृत्तेः सिद्धान्तः, आवृत्ति इत्युक्ते अभ्यासस्य सिद्धान्तः, मौखिककार्यस्य सिद्धान्तः। एवं प्रकारेण भिन्न भवन्ति एव। पश्यामः चेत् एवं प्रकारेण 7-8 सिद्धान्ताः शिक्षणक्षेत्रे अधिकः आवश्यकः भवति एव। चर्चां कुर्मः प्रत्येकसिद्धान्तानां विषये। ततः पूर्वं सामान्यरूपेण पश्यन्तु, शिक्षणलक्ष्यं किमस्ति? वयं छात्रान् किमर्थं ज्ञानं दद्मः, किमर्थम् अस्माकं वयं ज्ञानं दद्मः, किमर्थं छात्रान् पाठयामः, अस्माकं लक्ष्यं किम् अस्ति, एतदपि ज्ञातव्यं। शिक्षणलक्ष्यं भवति ज्ञानात् अज्ञानं प्रति। अस्माकं प्रथमं लक्ष्यं किं भवति? प्रथमं लक्ष्यं भवति ज्ञानात् अज्ञानं प्रति। इत्युक्ते छात्राः किं भवन्ति? तथा ज्ञानिनः न भवन्ति। ते यथा छात्रा बालाः किं कुर्वन्ति, गृहे भवन्ति,
गृहे धेनु इति केवलं माता वदति वदति नाम किं क्रीडनकं प्रदर्शय इदानीं भवति एतत् धेनु इति एषः धेनु इति अनन्तरम् एतत् किं भवति छात्रस्य सामान्यज्ञानम् इदानीं सः विद्यालयं प्रति गच्छति तत्र सः साक्षात् धेनुं पश्यति तत्र सः जानाति अच्छा एतदेव भवति धेनु इति अन्यथा स तु चित्रे केवलं पश्यति दूरदर्शनेषु केवलं पश्यति यथा लघुबालाः दूरदर्शनेषु व्याघ्रं पश्यन्ति किन्तु तेषां सम्यक् ज्ञानं कदा आगच्छति नाम ये ते यदा साक्षात् एव पशुशालासु एव जन्तवः पश्यन्ति व्याघ्रान् दृष्ट्वा एव ते जानन्ति एतद् व्याघ्रः अस्ति इति अतः ज्ञानं किम् अस्ति दूरदर्शने किमपि वयं दृष्टवन्तः दूरदर्शने व्याघ्रस्य चित्रं दृष्टवन्तः तद् भवति ज्ञानम् अज्ञानं किम् अस्ति प्रकृतपक्षे व्याघ्रः किम् कीदृशः अस्ति तद् ज्ञातुं पशुशालां प्रति गन्तव्यमेव अतः ज्ञानात् अज्ञानं प्रति कः नयति शिक्षा नयति एव चेतनात् अचेतनां प्रति तथैव अस्ति चेतन इत्युक्ते यद् चेतन इत्युक्ते ज्ञातव्यविषयः भवति अचेतन इत्युक्ते न ज्ञातव्यविषयः अस्ति यथा वयं किम् उक्तवन्तः नाम शरीरस्य अङ्गानां नामानि वयम् उक्तवन्तः एव हस्त इति केवलं दर्शितवन्तः अत्र किम् अस्ति चेतनविषयः इत्युक्ते सम्पूर्णः हस्तः भवति एव किन्तु हस्तमध्ये अङ्गुली अस्ति नखः अस्ति हस्तस्य कार्यं किम् अस्ति एतत् सर्वं किम् अस्ति अचेतनकार्यं भवति एव सरलात् जटिलं प्रति सरलतः जटिलं प्रति गच्छति एव एतदपि भवति शिक्षायाः कार्यम् अस्ति एव सरलं किमस्ति सरलं यदि सामान्यरूपेण वयं वदामः चेत् टेबुल् भवति इंग्लिश् भाषायां खलु टेबुल् इत्युक्ते 2 2 जा 4 2 3 जा 6 एतद् भवति किल तदेव किम् उच्यते सरलम् अस्ति अन्यथा बालकशब्दः लघुबालानां कृते किमस्ति बालकशब्दः अस्ति बालकशब्दस्य किम् अस्ति सरलम् अस्ति स मनसि स्थापयति किन्तु जटिलं किम् अस्ति इदानीं गच्छन् शब्दः वदतु राजन् शब्दः वदतु एतदस्ति जटिलम् अतः शिक्षाद्वारा किं कुर्मः वयं सरलतः जटिलं प्रति नयामः पूर्णात् अंशं प्रति पूर्वमेव उदाहरणम् उक्तवान् पूर्णं भवति हस्तः अंशः अस्ति तस्य प्रत्येक अंशः हस्तस्य प्रत्येक अंशः यथा हस्तस्य एकः अंशः अस्ति नखः हस्तस्य एकः अंशः भवति अङ्गुली एतेषां विषये अपि ज्ञानं अंशं प्रति इति निर्दिष्टात् सामान्यं प्रति अत्र एकः बिन्दुः अस्ति किमस्ति निर्दिष्टतः सामान्यं प्रति निर्दिष्टबिन्दुः किम् अस्ति यद् तथैव विश्लेषणात् संश्लेषणं प्रति प्रत्यक्षात् अप्रत्यक्षं प्रति एवं प्रकारेण किं भवति शिक्षण अस्माकं यद् लक्ष्यम् अस्ति तद् गच्छति एव इत्युक्ते शिक्षणलक्ष्यं किं किं भवति ज्ञानात् अज्ञानं प्रति चेतनात् अचेतनां प्रति सरलात् जटिलं प्रति पूर्णात् अंशं प्रति निर्दिष्टात् सामान्यं प्रति विश्लेषणात् संश्लेषणं प्रति प्रत्यक्षात् अप्रत्यक्षं प्रति एतत् सर्वं भवति अस्माकं शिक्षणलक्ष्यमेव सम्प्रति पश्यामः प्रत्येक शिक्षणसिद्धान्तानां विषये सम्प्रति आलोचयामः एव प्रारम्भिकसमये किम् अस्ति नियोजनस्य सिद्धान्तः अत्र किं लिखितमस्ति नियोजनस्य योजनकरणीयम् अस्ति नियोजनस्य सिद्धान्तः कक्षां प्रति शिक्षादानार्थं गमनात् पूर्वं पूर्वयोजना भवति यदा कदापि किं भवति प्रायतः महाविद्यालयेषु एषा परम्परा न दृश्यते किन्तु विद्यालयेषु एषा परम्परा सर्वदा दृश्यते एव शिक्षकः शिक्षादानार्थं गमनात् पूर्वम् अथवा शिक्षकः छात्रान् पाठनार्थं कक्षां प्रति गमनात् पूर्वं किं करोति पूर्वयोजना करोति इत्युक्ते पाठ्ययोजनायाः निर्माणं करोति अद्य कियत् पाठनीयं मम पुनश्च कियत् वक्तव्यं तत्र कियत् लेखनीयम् एतेषु विषयेषु सः किं करोति एकं पाठ्ययोजना निर्माणं करोति एव तदेव भवति नियोजनं शिक्षकः स्वकार्ये नियोजनं भवति आत्मनं नियोजनं करोति यत्र किं के बिन्दवः भवन्ति पाठ्ययोजना भवति एकबिन्दुः अस्ति किं पाठ्ययोजना भवति पाठ्ययोजनाद्वारा स छात्राणां स्तरं स ज्ञातुं तत्र पारयति शिक्षणसहायकसामग्र्यः भवति पुनश्च स्वयमपि आत्मनम् अपि स नियोजयति तत्र पाठ शिक्षादानार्थं किम् आवश्यकं नाम शिक्षणसहायकसामग्र्यः आवश्यकं यथा इदानीं पाठनीयम् अस्ति विषयवस्तु अस्ति पशुशाला विषये अथवा विषयवस्तु अस्ति देहलीनगर विषये अथवा अस्माकं राष्ट्रध्वजस्य विषये अस्ति अतः तदर्थम् आवश्यकानि उपकरणानि सः सङ्गृह्य एव गच्छति तदेव भवति नियोजनस्य सिद्धान्तः एव सामान्यतया पाठनेन सह शिक्षकस्य योजना भवति इति वदामः चेत् सामान्यरूपेण शिक्षादानेन सह शिक्षकस्य योजना नियोजन इत्युक्ते योजना या भवति या चिन्तनं भवति तदेव उच्यते नियोजनम् इति इत्युक्ते शिक्षादानेन सह अथवा शिक्षादानात् पूर्वं शिक्षकः आत्मनं यत्र नियोजयति तदेव उच्यते नियोजनम् इति इत्युक्ते प्रदानात् पूर्वं शिक्षकः किं करोति आत्मनं नियोजयति पाठ्ययोजनां निर्माति प्रश्नानाम् अभ्यासं कारयति प्रश्नान्
प्रश्नानाम् आवली स्थापयति, पुनश्च परीक्षोपयोगी प्रश्नान् स्थापयति, काठिन्य निवारणार्थं कठिनशब्दानां चयनं करोति, शिक्षणसामग्रीणां संग्रहः करोति, उपकरणानां संग्रहः करोति। एतत् सर्वं भवति नियोजनस्य सिद्धान्तः इति। परवर्ती अस्ति, यदि एतस्य पालनं कुर्मः चेत् किं भवति, कक्षा बहु आनन्ददायकी भवति। यदि पूर्वतः सिद्धतां कृत्वा यदि वयं कक्षां पाठनाय गच्छामः तर्हि कक्षायां किं भवति, कक्षा सम्पूर्ण आनन्ददायकं भवति। व्यक्तिगतरूपेण अहं वदामि, अहं यत्र पाठयामि तत्रापि पूर्वयोजनां कृत्वा गच्छामि चेत् नाम आत्मसन्तोषः प्राप्तिः भवति, किन्तु केवलम् एवं गत्वा एव पाठयामः चेत् तथा सन्तोषः न प्राप्तिः भवति। अतः नियोजने एव शिक्षकस्य नियोजनविषये सर्वदा ध्यानं दातव्यमेव। परवर्ती अस्ति कार्यशीलतायाः सिद्धान्तः। केषुचित् स्थानेषु भवन्तः एतद् क्रियाशीलतायाः सिद्धान्तः इति भवन्तः द्रष्टुं पारयन्ति एव। कार्यशीलता अथवा क्रियाशीलता उभयोः अर्थं प्रायः समानः अस्ति। सम्पूर्ण समानः इति न वदामि, किन्तु प्रायः समानः अस्ति एव। कार्यशीलतायाः सिद्धान्तः सामान्यतया यदि वयं पश्यामः, छात्राः किं भवन्ति, कार्यशीलताः भवन्ति। कार्यशीलता इति कार्यं कर्तुम् इच्छन्ति। यथा लघुबालाः भवन्तः यदि पश्यन्ति, यथा इदानीन्तनबालाः सन्ति, ते तु अधिकाधिकः दूरवाण्याः प्रयोगं कुर्वन्ति एव, अतः ते तथा कार्यशीलाः न भवन्ति। किन्तु किञ्चित् यदि 5 वर्षं पूर्वं यदि गच्छामः, तस्मिन् समये बालाः आसन्, ते दूरदर्शने तेषां रुचिः तथा न आसीत्। पुनश्च तेषां रुचिः कुत्र आसीत्, बहिः क्रीडने, बहिः भ्रमणे, किमपि करणे। यथा लघुबालं भवन्ति यदि एकं रेलयान क्रीडनकं ददाति, सः किं करोति, तद् नीत्वा स्थापयति, तस्य एकं पाठ भग्नं करोति, पुनश्च तद् योजयितुम् इच्छति। कथनस्य अभिप्रायः भवति, सः तद् कार्यं करोति, सः ज्ञातुम् इच्छति किं नाम एतद् रेलयानं कथम् अस्ति, एतस्य योजनं कथं भवति, एतस्य भग्नं कथं भवति, एतत् सर्वं सः ज्ञातुम् इच्छति, कर्तुम् इच्छति। अतः विद्यालयेषु भवन्तः द्रष्टुं पारयन्ति, ये छात्राः भवन्ति प्रायः, ते छात्राः किं कुर्वन्ति, छात्राणां कृते यत् प्रोजेक्ट् वर्क् भवति चेत् शीघ्रं कुर्वन्ति। लघुबालानां कृते लघु प्रोजेक्ट् वर्क् भवति, प्रोजेक्ट् इति प्रकल्पकार्यं भवति। किन्तु तदेव कार्यं यदि भवन्तः ज्येष्ठछात्राणां कृते ददाति, ते किञ्चित् विलम्बं कुर्वन्ति, किन्तु लघुछात्राः किं कुर्वन्ति, तेषां कृते चित्राङ्कनं भवति, सुन्दरहस्ताक्षरं भवति। इत्युक्ते कथनस्य अभिप्रायः अस्ति, तेषां कृते यत् किमपि अस्ति ते सर्वं कर्तुम् इच्छन्ति। लघुबालाः सामान्यतया छात्राः किं कुर्वन्ति, किमपि नूतनं कर्तुम् इच्छन्ति। भाषाकक्षा समये यदि कदापि वयं छात्रान् पाठयामः, छात्रान् किञ्चित् कार्यशीलतां करणीयमेव, कार्यस्य योजनीयमेव। अतः अस्माकं सर्वदा ध्यानं कुत्र भवेत् नाम छात्राणां प्रश्नोत्तरद्वारा। छात्राणां मध्ये कार्यं किं भवेत्, कक्षा मध्ये प्रश्नोत्तरकार्यक्रमः भवेत् एव, साहित्यिककार्यक्रमः भवेत् एव, साहित्यविषये चर्चा। अद्य कालिदासस्य विषये सामान्यरूपेण चर्चा भवतु, श्वः पुनश्च भासस्य विषये चर्चा भवतु। एवं प्रकारेण भिन्न साहित्यिकानां विषये चर्चा भवेत्, तत्रापि अस्माकं ध्यानं भवेत् एव। पुनश्च गीता प्रहेलिकाद्वारा गीतं च कक्षां चालनीयं। केवलं कक्षां प्रति गत्वा केवलं भाषणं प्रति न आगन्तव्यं। मध्ये कक्षामध्ये लघुबालानां कृते एकं गीतं भवेत्, काश्चन प्रहेलिकाः भवेत्। अनेन किं भवति, छात्राणां पठने रुचिः आगच्छति। अतः अस्माकं सर्वदा कार्यशीलता, यथा छात्राः कार्यशीलाः भविष्यन्ति तदर्थं ध्यानं दातव्यमेव। अतः किं करणीयं, साहित्यिककार्यक्रमः करणीयं, पुनश्च गीतप्रहेलिका इत्यादीनां व्यवस्था करणीयं, पुनश्च यत्किमपि छात्राणां कृते रोचते, छात्राणां स्तरं दृष्ट्वा तत्सर्वं भवन्तः कर्तुं शक्नुवन्ति एव। अतः इदानीं पर्यन्तं वयं सिद्धान्तद्वयानां विषये चर्चां कृतवन्तः। एकमस्ति नियोजनस्य सिद्धान्तः, यत्र शिक्षकः स्वयम् आत्मानं नियोजयति, येन कक्षा अत्यन्त आनन्ददायकः भवति। अनन्तरं भवति कार्यशीलतायाः सिद्धान्तः, छात्राणां कृते सर्वदा कार्यकरणं दातव्यं। मनोवैज्ञानिकानाम् अपि मतं भवति, ये छात्राः कार्यशीलताः भवन्ति ते छात्राः किं भवन्ति, अधिकं जानन्ति। सामान्यतः छात्राः किं भवति, ये छात्राः कार्यशीलता भवन्ति ते कृत्वा ज्ञातुम् इच्छन्ति। यदि छात्राणां कृते वयं किमपि दद्मः चेत् ते तत् कृत्वा ज्ञातुम् इच्छन्ति, न तु अन्यस्य उपरि, ते अन्य उपरि एव निर्भरशीलाः भवन्ति। अस्तु, अग्रे पश्यामः सम्प्रति। सर्वदा अस्माकं ध्यानं भवेत् एव, छात्राः यथा सक्रियतां प्रदर्शयिष्यन्ति, अतः मध्ये अपि कक्षासु कदाचित् ग्रूप् एक्टिविटी अपि करणीयमेव। परवर्ती बिन्दुः भवति रुचेः सिद्धान्तः। रुचिनिमित्तं सिद्धान्त, रुचिवर्धनार्थं, छात्राणां रुचिवर्धनार्थम् एकः सिद्धान्तः अस्ति, तदुच्यते एव रुचिसिद्धान्तः इति।
किं नाम रुचि रुचि इत्युक्ते भवन्तः रुचि इति शब्दं श्रुत्वा भवन्तः ज्ञातुम् अर्हन्ति। व्याकरणे रुचि इति धातुः प्रयोगः भवति चतुर्थीविभक्तिमध्ये, अर्थात् यस्मै रोचते इत्युक्ते यस्मै रोचते तत्र एव किं भवेत्, चतुर्थीविभक्ति भवेत् एव। रुचि छात्राणां कृते किं रोचते, यदि कक्षां प्रति गत्वा भवन्तः साक्षात् पाठनस्य प्रारम्भं कुर्वन्ति, छात्राः पठितुम्, अतः मध्ये मध्ये भवन्तः किं कुर्वन्ति, कथा वदन्ति, मध्ये मध्ये कक्षामध्ये एव लघु नाटकानाम् अभ्यासं कारयति, कक्षामध्ये लघु लघु भवन्तः अभिनयं कुर्वन्ति, प्रहेलिकानाम् अभ्यासं कुर्वन्ति, अन्ताक्षरी कारयन्ति। अनेन किं भवति एव छात्राणां किं भवति, रुचिवर्धनं भवति। एतेषु क्षेत्रेषु छात्राणाम् इच्छा अधिकं भवति एव। अतः रुचि उत्पादनार्थं किं करणीयं, शिक्षणक्षेत्रे प्रारम्भिकसमये उपकरणानां प्रयोगः सर्वदा करणीयमेव। यदि उपकरणः अस्ति चेत् सम्यक्, अन्यथा दृश्यश्रव्य उपकरणानां प्रयोगः करोति चेत् इतोपि वरं। यतोहि इदानीं संस्कृतक्षेत्रे तथा दृश्यश्रव्य उपकरणानां प्रयोगः न भवति, अतः दृश्यश्रव्य उपकरणानां प्रयोगः भवेत्। पुनश्च चित्राणि, यदि दृश्यश्रव्य उपकरणानि न सन्ति तर्हि चित्राणि तत्र दर्शयितुम् अर्हन्ति, यथा गोपालकृष्णगोखले भवतु, अथवा भारतस्य भूतपूर्व नाम कश्चन राष्ट्रपति अथवा प्रधानमन्त्री, एतेषां विषये यदि पाठयन्ति चेत् तस्मिन् स्थाने भवन्तः तेषां चित्राणाम् अपि सङ्ग्रहं कर्तुम् अपि अर्हन्ति एव। इतोपि भवन्तः कक्षामध्ये छात्राणां रुचिवर्धनार्थं सङ्गीतस्पर्धा कर्तुम् अर्हन्ति, अन्ताक्षरी प्रतियोगिता कर्तुम् अर्हन्ति, येन छात्राणां किं भवति, पठने किञ्चित् अधिकं रुचिः आगच्छति। यदि छात्राणां कृते वयम् एवं प्रकारेण व्यवस्थां कुर्मः चेत् किं भवति, छात्राणां पठने किञ्चित् रुचिः आगच्छति। अतः करोनायाः परं ये केऽपि छात्राः विद्यालयं गतवन्तः, सर्वकारेण उक्तं तेषां कृते किं पाठनं न भवतु, ते केवलं यथा क्रीडिष्यन्ति तस्य व्यवस्थां करोतु इति। अतः एतदेव आसीत् एव रुचेः सिद्धान्तः इति। परवर्ती समये अस्ति अभिप्रेरणायाः अथवा पुनर्वलनस्य सिद्धान्तः। परवर्ती सिद्धान्तः किम् अस्ति, अभिप्रेरणा अथवा पुनर्वलनस्य सिद्धान्तः इति। अभिप्रेरणा अथवा पुनर्वलनस्य सिद्धान्तः। अभिप्रेरणा विषये तु भिन्नरूपेण वयं पठामः, किन्तु किम् अभिप्रेरणा सिद्धान्तः किम् अस्ति एकवारं पश्यन्तु। यस्मिन् कौशले छात्रः दुर्बलः भवति तस्मिन् कौशले छात्रस्य विकासार्थं शिक्षकः सततं प्रयासरतः भवत्येव। कथनस्य अभिप्रायः अस्ति, शिक्षणार्थं भाषापाठनार्थं 4 कौशलानि सन्ति एव, यत् खलु समग्र विश्वे प्रचलति एव। यथा तानि कौशलानि च वर्तन्ते, नाम प्रारम्भिकसमये भवति श्रवणम्, अनन्तरं भाषणं, तृतीय अस्ति पठनम्, अन्ते अस्ति लेखनम्। इत्युक्ते 4 कौशलानि सन्ति एव। एतेषां 4 कौशलानां किं भवेत्, सर्वदा सर्वे छात्राः दक्षाः सन्ति इति न वक्तव्यं। केचन छात्राः दुर्बलाः भवन्ति, यथा केचन छात्राः भाषणे दक्षाः सन्ति किन्तु लेखने पठने दुर्बलाः सन्ति, केचन छात्राः श्रवणे दुर्बलाः सन्ति किन्तु पठने लेखने नाम समृद्धाः सन्ति। अतः सर्वदा किं करणीयं, कश्चन छात्रः यदि कुत्रचित् त्रुटिं करोति भ्रमवशात्, तत्रैव तस्य समाधानं करणीयमेव। तस्य कृते किञ्चित् वक्तव्यमेव, भवान् सम्यक् कार्यं करोति, इतोपि किञ्चित् प्रयासं करोतु, सम्यक् भविष्यति। एवं प्रकारेण किञ्चित् अभिप्रेरणा दातव्या एव। सामान्यरूपेण कदाचित् तेषां कृते वक्तव्यं, भवतः अत्र त्रुटिः भवति, अग्रे तस्य समाधानं करोतु, उच्चारणक्षेत्रे अपि तथैव ध्यानं दातव्यमेव। अनेन किं भवति, छात्राणां समस्यायाः समाधानं भवति एव। मध्ये मध्ये अपि छात्रेभ्यः अभिप्रेरणा दातव्या अपि। मध्ये मध्ये छात्राः किञ्चित् ये खलु दुर्बलाः सन्ति तेषां कृते अपि किञ्चित् अभिप्रेरणा दातव्या। अतः मध्ये मध्ये नूतनाः कथा वक्तव्या, मध्ये मध्ये लघु उत्सवानाम् अपि विद्यालये आयोजना करणीया। नाम उत्सवः इत्युक्ते क्रीडायाः उत्सवः अस्ति एकः, तेनापि छात्रः किं भवति, कथनस्य अभ्यासं करोति। यदि कथने दुर्बलः अस्ति, लघु उत्सवः अस्ति, अत्र सर्वे वक्तव्यम् एकमेकं वाक्यं, तत्रापि सः वक्तुं क्षमा भवति। अतः एतादृशानां नाम छात्राणां विकासार्थम् अभिप्रेरणामपि मध्ये मध्ये दातव्यमेव। परवर्ती बिन्दुः भवति, पञ्चमः सिद्धान्तः अस्ति व्यक्तिगतपरिवर्तनस्य सिद्धान्तः। पश्यामः चेत् व्यक्तिगतरूपेण ध्यानं दातव्यमेव। किमस्ति व्यक्तिगतपरिवर्तनस्य सिद्धान्तः। यदि सामान्यरूपेण वयं पश्यामः, कक्षायां त्रिविधाः छात्राः सन्ति। एकं भवति कुशाग्रछात्रः, तदनु भवन्ति सामान्यछात्राः, अन्ते भवन्ति एव मन्दबुद्धिछात्राः। एवं प्रकारेण कक्षासु त्रिगुणात्मकाः छात्राः भवन्ति। कुशाग्रछात्राः ये सन्ति ते तु सम्पूर्णबुद्धिमान् जनाः भवन्ति। ते एकवारं कमपि विषयं पठित्वा एव तत् स्मरणे स्थापयन्ति।
किन्तु सामान्य छात्राः ये भवन्ति ते किञ्चित् दुर्बलता अधिकं भवति, कुशाग्रता न्यूनं भवन्ति। अतः ते कमपि विषयं वारं द्विवारं त्रिवारं पठन्ति चेत् एव तेन ते किमपि वक्तुं पारयन्ति। पुनश्च मन्दबुद्धिछात्राः सन्ति ये खलु वारं पठनात् परमपि तेषां भाग्योदयं न भवति एव। अतः अत्र किं वदति, एतादृशानां छात्राणां कृते अस्माकं कृते किं करणीयं नाम व्यक्तिगतरूपेण ध्यानं दातव्यं। कश्चन मन्दबुद्धिछात्रः अस्ति इत्युक्ते सः बहुवारं पठति तथापि तस्य स्मरणे न भवति, तत्र गत्वा अस्माकं ध्यानं दातव्यं तस्य कुत्र कुत्र त्रुटिः भवति, त्रुटीनां वयं मार्जनं कथं कुर्मः, एतेषु विषयेषु अस्माकं तत्र ध्यानं दातव्यमेव। येन किं भवति तत्र यत्किमपि दोषः अस्ति तेषां दोषाणामेव तत्रैव निवारणं भवति एव। यथा ये छात्राः पठने दुर्बलाः सन्ति तेषां कृते किं करणीयं, ये खलु लेखने दुर्बलाः सन्ति तेषां कृते किं करणीयं, ये खलु शुद्ध उच्चारणे भवन्ति तेषां कृते किं करणीयम्, एतेषु सर्वेषु विषयेषु अस्माकं तत्र ध्यानं भवेत् व्यक्तिगतरूपेण। यतोहि सर्वेषु कक्षासु समानछात्राः न सन्ति, अतः किं करणीयं तत्र व्यक्तिगतरूपेण ध्यानं दातव्यमेव। येषाम् उच्चारणे दुर्बलता अस्ति तेषाम् उच्चारणविषये ध्यानं दातव्यं, येषां लेखने अशुद्धता भवति तेषां लेखने ध्यानं दातव्यमेव। शिक्षकस्य प्रतिछात्रेषु ध्यानं भवेत्, व्यक्तिगतध्यानद्वारा छात्राणां समस्या दूरीभवति। यदि व्यक्तिगतरूपेण वयं छात्रान् पश्यामः तेन किं भवति छात्राणां समस्यायाः समाधानं भवति एव। परवर्ती बिन्दुं प्रति गच्छामः, इत्युक्ते षष्ठसिद्धान्तः किम् अस्ति, जीवनयोजनस्य सिद्धान्तः। अस्माकं शिक्षणं सर्वदा जीवन उपयोगी भवेत् एव। नूतन शिक्षानीतिं यदि भवन्तः दृष्टवन्तः तत्रापि तथैव उल्लिखितः अस्ति, यद् शिक्षणम् अस्ति तद् जीवन उपयोगी भवेत् इति। यथा वयं पश्यामः प्रमाणपत्राणि, यथा दशमीकक्षा प्रमाणपत्रं, तत् प्रमाणपत्रं कुत्र आवश्यकं भवति इत्युक्ते यदि पश्यामः चेत् तत् प्रमाणपत्रम् आगच्छति यदा सर्वकारीयक्षेत्रेषु अथवा अन्यक्षेत्रेषु जन्मदिनाङ्कस्य निर्धारणं करोति, तस्मिन् यथा जन्मगत प्रमाणपत्ररूपेण तत् कार्यं करोति, तथैव दशमीकक्षायाः प्रमाणपत्रं भवति एव। कथनस्य अभिप्रायः भवति, वयं 10 वर्षाणि दशमकक्षापर्यन्तं पठितवन्तः, किन्तु तस्य प्रमाणपत्रं किम् अस्ति, यदि तथैव कश्चन यदि कस्मिन् विषये न्यूनम् अङ्कान् आनयति तर्हि तस्य किं प्रमाणपत्रं नष्टं वा, तस्य 10 वर्षाणि नष्टं वा न, तस्य योजनम् अपि तथैव करणीयम् अस्ति। छात्राः केवलं पठित्वा सम्यक् अङ्कान् आनयन्तु इति न, अङ्क आनयनेन साकं ते यथा अग्रे गत्वा कार्यं करिष्यन्ति, यत्किमपि पठितवन्तः तस्य व्यवहारं स्वस्य जीवनेषु करिष्यन्ति, तत्रापि अस्माकं ध्यानं भवेत् एव। नाम ते गत्वा अनन्तरं गत्वा ते उद्योगशालिनः भवन्तु, ते विभिन्नेषु क्षेत्रेषु कार्यं कुर्वन्तु, एतत् सर्वम् अस्माकं किं भवति शिक्षणस्य सिद्धान्तः भवति एव। यत्किमपि यथा सः पठितवान् इदानीं पठनात् परं सः किं करोति, कुत्रचित् व्यवसायं करोति अथवा कुत्रचित् उद्योगं करोति, तत्रैव किं भवति अस्माकं जीवनस्य जीवनयोजनस्य सिद्धान्तः भवति एव। पुनश्च अस्ति अस्माकं पाठनसमये अपि उदाहरणानि अपि तादृशानि भवेत् एव। यत्किमपि तत्सर्वं यत्किमपि किं भवेत् नाम जीवन उपयोगी भवेत्, तादृशानि उदाहरणानि अपि वक्तव्यानि येन किं भवति तस्य छात्रस्य जीवनेन सह आत्मजीवनेन सह एव सम्पर्कः भवेत् एव। अनेन किं भवति सः तं विषयं शीघ्रमेव अधिगृह्णाति। यदि कञ्चित् विषयं वयं केवलं पाठयामः, उदाहरणं स्थापयामः, किन्तु समानरूपेण यदि तद् छात्रस्य जीवनेन सह अथवा आत्मजीवनेन सह सम्बन्धितः भवति तादृश उदाहरणमपि स्थापनीयं, येन तद्विषये किं भवति शीघ्रातिशीघ्र छात्रस्य स्मरणे भवति एव। अतः जीवनयोजनस्य सिद्धान्तः एतत् वदति एव। परवर्ती अस्ति आवृत्तेः सिद्धान्तः। आवृत्ति इत्युक्ते मौखिकं भवति एव, यत् रटनप्रक्रिया अस्ति इति वक्तुम् अर्हन्ति एव। शिक्षामनोवैज्ञानिकानां मतानुसारं भाषाशिक्षणे आवृत्तेः महत्त्वम् अधिकं भवति। यदि पश्यामः चेत् भाषाशिक्षणक्षेत्रे आवृत्तेः महत्त्वम् अधिकं भवति, अधिक आवृत्तेः आवश्यकता भवति। यथा अन्यभाषासु आवृत्तेः आवश्यकता नास्ति, किन्तु संस्कृतभाषाक्षेत्रे अधिक आवृत्तेः आवश्यकता भवति। यथा भवन्तः द्रष्टुम् अर्हन्ति शब्दरूपाणाम् अभ्यास आवृत्ति, पुनश्च धातुरूपाणाम् आवृत्ति भवतु। इदानीं तथा आवृत्तेः प्रक्रिया न चलति, पूर्वं तु गुरुकुलेषु आसीत् एव रामचरितमानसस्य आवृत्ति अथवा वेदानाम् आवृत्ति। मनोवैज्ञानिकानां मतं किम् अस्ति, आवृत्तिद्वारा भाषाशिक्षणे छात्राणां लाभः भवति एव। यदि छात्राः अधिकाधिक आवृत्तिं कुर्वन्ति ते विषयान् स्मरणं कुर्वन्ति,
यदि मनोवैज्ञानिकानां मतं भवति, यदि छात्राः किं कुर्वन्ति, अधिकाधिक किं आवृत्तिं कुर्वन्ति, अधिकाधिक रटनं कुर्वन्ति चेत् तेन किं भवति, छात्राणां स्मरणशक्तिः वर्धते एव। तदर्थं संस्कृतशिक्षकत्वेन प्रत्यहं सुभाषितानां, प्रहेलिकानां, गीतानाम् आवृत्तिः करणीया एव। तथैव किम् अस्माकं दायित्वं भवेत्, यदि भाविनिकाले भवन्तः शिक्षकं भवन्ति तस्मिन् समये भवतां सर्वेषां किं दायित्वं भवेत् नाम आवृत्ति कथं कारयिष्यन्ति, केषां कारयिष्यन्ति, प्रारम्भिकसमये सुभाषितानां कुर्वन्तु। प्रारम्भतः यदि छात्राणां रटनप्रक्रियायां किं स्थापयन्ति, शब्दरूपं स्थापयन्ति चेत् छात्राः न इच्छन्ति। अतः किं कुर्वन्तु, प्रारम्भिकसमये सुभाषितानां कुर्वन्तु, संस्कृतगीतानां कुर्वन्तु, प्रहेलिकानां कुर्वन्तु। एतेषां यदि भवन्तः आवृत्तिं कारयन्ति छात्राणां, तेन छात्राणां बहु लाभः भवति एव। अतः आवृत्तिसिद्धान्तः एतद् वदति यत् छात्राणां मौखिककार्यस्य वर्धनार्थं सर्वदा किं भवेत्, आवृत्तिः अग्रे चलनीयमेव। परवर्ती अस्ति स्वाभाविकतायाः सिद्धान्तः। अत्यन्तं महत्त्वपूर्णः भागः अस्ति, एतस्य विषये अहं न लिखितवान् किमपि। स्वाभाविकतायाः सिद्धान्तः। स्वाभाविकतायाः सिद्धान्ते किं भवति, प्रायः वयं पश्यामः किं भवति, मातृभाषां छात्राः आनन्देन स्वीकुर्वन्ति, हिन्दीभाषामपि तथैव सरलतया ते अवगन्तुम् अर्हन्ति। किन्तु भवन्तः यदि संस्कृतभाषां पश्यन्ति, छात्राः तथा तां भाषामेव ग्रहीतुं समर्थाः न भवन्ति। तस्य कारणं किम् अस्ति, संस्कृतभाषायाः प्रयोगः विद्यालयक्षेत्रे, शिक्षादानक्षेत्रे इतर अन्यत्र नास्ति। एतस्मात् कारणात् छात्राः किं भवन्ति, संस्कृतभाषां स्वाभाविकरूपेण ग्रहीतुं न समर्थाः भवन्ति। अतः शिक्षकस्य ध्यानं तत्र भवेत्, यदा कदापि सः कक्षामध्ये पाठयति तस्मिन् समये जीवनेन सह किञ्चित् योजयित्वा पाठनीयं। यथा तत्र किं भवेत्, स्वाभाविकरूपेण संस्कृतकक्षां संस्कृतेन एव पाठनीयम्। अनेन संस्कृतभाषाविषये ते सामान्यरूपेण जानन्ति, सम्पूर्णं न पाठयितुम् अर्हति, मध्ये मध्ये मातृभाषाप्रयोगं कर्तुम् अर्हति, किन्तु अधिकाधिक संस्कृतस्य प्रयोगः करेत्, अनेन भाषा स्वाभाविकी अस्ति इति सः चिन्तयति। तथैव किं भवेत्, कक्षासु दृश्यश्रव्य उपकरणानां प्रयोगः भवेत्, येन अपि सः चिन्तयेत् यथा कक्षा सामान्यम् अस्ति इति। अनेन छात्राणां शिक्षणक्षेत्रे अथवा संस्कृतभाषाक्षेत्रे किञ्चित् आनन्दम् आगच्छति एव। मित्राणि, एतदेव अद्यतन केचन सिद्धान्ताः आसन्, येषां विषये वयं चर्चां कृतवन्तः। यदि एतेषां शिक्षणसिद्धान्तानां विषये शिक्षकः सम्यक् रूपेण परिपालनं करोति, कक्षायाम् अपि तथैव पाठयति, तेन किं भवति, छात्राणां बहु लाभः भवति। एतेषां नाम सिद्धान्तानां परिपालनेन छात्राणां बहु लाभः भवति एव। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं चर्चां कृतवन्तः शिक्षणसिद्धान्तानां सम्पर्के। पुनश्च मिलामः अन्यस्मिन् सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, पुनः मिलामः आगामि सत्रे। नमस्कारः।